नमो नमो मित्राणि। अद्य पुनः बहूनां दिवसानां व्यवधानानन्तरं वयं सर्वे संगताः स्मः सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गत भादिप्रकरण पाठे। विगते 43 पाठे गाध्री प्रतिष्ठा लिप्सयोर्ग्रन्थे च इत्यस्य धातोः रूपाणि निगदितानि। अद्य बाध्रीलोडने इति धातुम् आरभ्य अग्रे ये धातवः सन्ति तेषां धातूनां रूपाणि अस्माभिः वक्ष्यन्ते। प्रक्रिया तो या एद धातौ स्पर्ध धातौ गाध्री धातौ च उक्ता सैव वर्तते। यत्र प्रक्रियायां कश्चन विशेषः भविष्यति, किंचित कार्य विशेष विधायकं सूत्रम् आगमिष्यति, तत्र तस्य सूत्रस्य व्याख्यान पुरस्सरं प्रक्रिया वक्ष्यते। अन्यथा केवलं धातु रूपाणि एव वक्तव्यानि, पुनः पुनः प्रक्रिया स्मारणस्य आवश्यकता नास्ति इति वयं मन्यामहे। प्रथमं बाध्रीलोडने इत्यस्य धातोः रूपाणि वक्तव्यानि। अयमपि धातुः ऋदित वर्तते। धातुः ऋदितस्य फलम् उक्तमेव पूर्वं, नागलोपि शाश्वप्रदिताम् इति सूत्रेण उपधारश्वस्य निषेधो मा भूत्, अनिषेध उपधारश्वो मा भूत्, उपधारश्वस्य निषेधो यथा स्यात् तदर्थं ऋदितकरणं वर्तते। लटि धातोः वर्तमान क्रियावृत्तेर्धातोर् लटि कर्तरी अर्थे प्रथम पुरुषैक वचने तादेशे शपि टेः प्रत्ययस्य टेः एत्वे बाधते इति रूपम्। एवं लटि बाधते, बाधेते, बाधन्ते, बाधसे, बाधेथे, बाधध्वे, बाधे, बाधावहे, बाधामहे इति रूपाणि भवन्ति। लिटि धातोः द्वित्वे कृते पूर्वस्य अभ्याससंज्ञायां हलादिः शेषः इत्यनेन हलादिशेषे आकारस्य ह्रस्वः इत्यनेन ह्रस्वादेशे तस्य एषादेशः झस्य इरेच आदेशो भवति। बलादेः अर्धातुकस्य इडागमो भवति से इत्यादि। तेन लिटि रूपाणि भवन्ति। बबाधे, बबाधाते, बबाधिरे, बबाधिषे, बबाधाथे, बबाधिद्वे, बबाधे, बबाधिवहे, बबाधिमहे। लुटि बाधिता, बाधितारौ, बाधितारः, बाधितासे, बाधितासाथे, बाधिताद्वे, बाधिताहे, बाधितास्महे, बाधितास्महे। एवं लृटि बाधिष्यते, बाधिष्येते, बाधिष्यन्ते, बाधिष्यसे, बाधिष्येथे, बाधिष्यद्वे, बाधिष्ये, बाधिष्यावहे, बाधिष्यामहे। लोटि बाधतां, बाधेतां, बाधन्तां, बाधस्व, बाधेतां, बाधध्वं, बाधै, बाधावहै, बाधामहै। लङि अबाधत,
त अबाधेताम अबाधंत अबाधता अबाधेताम अबाधत्वम अबाधे अबाधा वही अबाधा मही। विधिलिंगी बाधेत बाधेयाताम बाधेरन बाधेथा बाधेयाताम बाधेत्वम बाधेय बाधे वही बाधे मही। आशीर्लिंगी बाधिशिष्ट बाधिशीयास्ताम बाधिशीरन बाधिशिष्ठा बाधिशीयास्ताम बाधिशीध्वम बाधिशीय बाधिशी वही बाधिशी मही। लुंगी अबाधिष्ट अबाधिशाताम अबाधिशत अबाधिष्ठा अबाधिशाताम अबाधिध्वम अबाधिध्वम रूपद्वयम् अबाधिशी अबाधिष्महि अबाधिष्महि। लृंगी अबाधिष्यत अबाधिष्येताम अबाधिष्यन्त अबाधिष्यथा अबाधिष्येताम अबाधिष्यध्वम अबाधिष्ये अबाधिष्यामहि अबाधिष्यामहि। अस्य धातोः व्याकरणेन सह घनिष्ठः सम्बन्धोऽस्ति। अत्र व्याकरणे बाध्य बाधक भावो अतीव भवति। पूर्वं बाधते परम परम बाधते नित्यम नित्यम अपि बाधते अंतरंगम अंतरंगम अपि बाधते अपवादः अपवादः बलीयान् भवति। पूर्व पर नित्यांतरंगापवादानाम् उत्तरोत्तर बलीयः। अनेकाः सन्ति परिभाषाः यत्र बाध्य बाधक भावे कः विधिः कम विधिं बाधते इति व्यवस्था कृता वर्तते। मध्येपवादाः पूर्वान् विधीन् बाधन्ते नोत्तरान् एवमेव अनेकाः परिभाषाः सन्ति। प्रसिद्धोस्ति लोके भारो न बाधते राजन् यथा बाधति बाधते। राज्ञः महाराजस्य भोजस्य कस्यचन भारवाहकस्य च मध्ये संवाद रूपेण इयम् उक्तिः अत्यन्तं सुप्रसिद्धा प्रचलिता वर्तते। राजा कंचन भारवाहकं पप्रच्छ किं भोः अयं भारः भवता शिरसि यः उह्यते सः भारः भवन्तं बाधति। ज्ञानपूर्वकम् एतादृशम् अशुद्धं शब्दं प्रायुङ्क्त राजा यत् पश्यामः अयं भारकः मम वाक्यस्य अशुद्धिं जानाति न वा जानाति। भाषा विषये कीदृशं ज्ञानं वर्तते भारवाहकस्यापि इति बुद्ध्या। तदनन्तरं तेन भारवाहकेन उत्तरितं भारो न बाधते राजन्। हे राजन् मम शिरसि यः भारः अस्ति सः मां न बाधते न पीडयति। यथा त्वया प्रयुक्तेन बाधति शब्देन मे शिरसि भारः आगतः। अहं खिद्ये त्वया अशुद्धं प्रयुक्तं बाधति इति शब्दं श्रुत्वा यतोहि अयं बाध धातुः परस्मैपदी नास्ति आत्मनेपदी वर्तते अनुदात्तेत्वात्। तर्हि पीडने अर्थे अस्य धातोः प्रयोगो भवति। बाद्रि बाधने लोडने लोडनं प्रतिघातः प्रतिघातो नाम पीडनम्। अग्रे नात्री नाध्री
एतौ धातुस्तः याच्योपतापैश्वर्याशीषु याच्या याचनम प्रार्थनम उपतापः ज्वर जनिता पीड़ा उपताप ऐश्वर्यम ईश्वरत्वम आशीः शुभाशंसनम आशासनम एतेषु अर्थेषु एतौ द्वौ धातु वर्तेते एतौ उभावपि ऋदितौ स्तः ऋदित्वस्य फलं तु उक्तमेव अणौचङ्ग्य उपधाया ह्रस्वः इति सूत्रेण प्राप्तस्य उपधा ह्रस्वस्य निषेधः। तत्र वार्तिकम् एकम् अस्ति आशिषि नाथ इति वाच्यम्। अनेन वार्तिकेन किं क्रियते अत्र अनुदात्तङ्गित आत्मनेपदम् इति सूत्रात् आत्मनेपदम् इत्यनुवर्त्यते। तेन अस्य वार्तिकस्य अर्थो भवति आशिषि अर्थे नाथ धातोः विहितस्य लकारस्य स्थाने आत्मनेपदं भवति। आत्मनेपदसंज्ञकाः प्रत्ययाः तादयः आदेशाः भवन्ति। तत्र प्रश्नः भविष्यति नाथ धातुस्तु अनुदात्तेत वर्तते, अतः अनुदात्तेत्वात् न केवलम् आशिषि अपितु सर्वेषु अर्थेषु आत्मनेपदं तु प्राप्तमेव अस्ति। अतः किमर्थम् अनेन वार्तिकेन आशिषि अर्थे आत्मनेपदं विधीयते। इदम् आत्मनेपद विधानं तु अनर्थकं संजातम्। यदि अयं धातुः परस्मैपदी स्यात् तदा अर्थ विशेषे आत्मनेपद विधानं सार्थकं स्यात्। अयं तु परस्मैपदी नास्त्येव, नित्यम् आत्मनेपदी वर्तते। अतः वार्तिकेन आत्मनेपद विधानं किमर्थम्? तर्हि वक्तव्यं यत् आत्मनेपद विधानं व्यर्थं सत् नियमयति। नियमार्थम् इदं वार्तिकम्। किं नियमयति? यत् नाथ धातोः आत्मनेपदं यदि भवति तर्हि आशिषि एव अर्थे भवति, न तु अर्थान्तरे। अन्येषु अर्थेषु आत्मनेपदं न भवति किन्तु परस्मैपदम् एव भवति। तेन आशिषि अर्थे अयं धातुः आत्मनेपदी, याच्यायाम् उपतापे ऐश्वर्ये च अर्थे अयं नाथ धातुः परस्मैपदी अस्ति। अतः अस्य धातोः रूपाणि उभयोरपि पदयोः प्रयोक्तव्यानि भवन्ति। प्रथमं आशिषि अर्थे आत्मनेपदे एव रूपाणि वक्तव्यानि। तानि एवं भविष्यन्ति नाथते, नाथेते, नाथन्ते, नाथसे, नाथेथे, नाथद्वे, नाथे, नाथावहे, नाथामहे। लिटि धातुर्द्वित्वे अभ्यास से हलादिशेषे आकारस्य ह्रस्वे आकारे ननाथे, ननाथाते, ननाथिरे, ननाथिषे, ननाथाथे, ननाथिद्वे, ननाथे, ननाथिवहे, ननाथिमहे। लुटि नाथिता, नाथितारौ, नाथितारः, नाथितासे, नाथितासाथे, नाथिताद्वे, नाथिताहे, नाथितास्वहे, नाथितास्महे। लृटि नाथिष्यते, नाथिष्येते, नाथिष्यन्ते, नाथिष्यसे, नाथिष्येथे, नाथिष्यद्वे, नाथिष्ये, नाथिष्यावहे, नाथिष्यामहे। लोटु लोटि लोटि नाथतां, नाथेतां, नाथन्तां, नाथस्व, नाथेथां, नाथध्वं, नाथै, नाथावहै, नाथामहै। लङि
अनाथत अनाथेताम अनाथंत अनाथथाः अनाथेताम अनाथध्वम अनाथे अनाथावहि अनाथामहि विधिलिंगी नाथेत नाथेयाताम नाथेरन् नाथेथाः नाथेयाताम नाथेध्वम नाथेय नाथेवहि नाथेमहि आशीर्लिंगी नाथिशिष्ट नाथिशीयास्ताम नाथिशीरन् नाथिशिष्ठाः नाथिशीयास्थाम नाथिशीध्वम नाथिशीय नाथिशीवहि नाथिशीमहि लुङि अनाथिष्ट अनाथिशाताम अनाथिशत अनाथिष्ठाः अनाथिशाताम अनाथिध्वम अनाथिध्वम अनाथिषि अनाथिष्वहि अनाथिष्महि लृङि अनाथिष्यत अनाथिष्येताम अनाथिष्यन्त अनाथिष्यथाः अनाथिष्येताम अनाथिष्यध्वम अनाथिष्ये अनाथिष्यावहि अनाथिष्यामहि एतानि रूपाणि आशिषि अर्थे भवन्ति याच्यादिषु अन्येषु अर्थेषु परस्मैपदे रूपाणि भवन्ति बहुधातुवत् परस्मैपदे रूपाणि वक्तव्यानि प्रक्रिया बहुधातुवत् ज्ञेया तत्र शपि परे गुणः अवादेशो भवति अत्र गुणस्य अवसरः नास्ति लटि टिपि शपि सम्मेलने नाथति इति रूपं भवति नाथति नाथतः नाथन्ति नाथसि नाथथः नाथथ नाथामि नाथावः नाथामः लिटि ननाथ ननाथतुः ननाथुः ननाथिथ ननाथथुः ननाथ ननाथ ननाथिव ननाथिम लुटि नाथिता नाथितारौ नाथितारः नाथितासि नाथितास्थः नाथितास्थ नाथितास्मि नाथितास्वः नाथितास्मः लृटि नाथिष्यति नाथिष्यतः नाथिष्यन्तु नाथिष्यन्ति नाथिष्यसि नाथिष्यथः नाथिष्यथ नाथिष्यामि नाथिष्यावः नाथिष्यामः लोटि नाथतु नाथतात् नाथतां नाथन्तु नाथ नाथतात् नाथतं नाथत नाथानि नाथाव नाथाम लङि अनाथत अनाथतां अनाथन् अनाथः अनाथतं अनाथत अनाथं अनाथाव अनाथाम विधिलिंगी नाथेत नाथेयात् नाथेतां नाथेत नाथेतां नाथेयुः नाथेः नाथेतं नाथेत नाथेयं नाथेव नाथेम आशीर्लिंगी नाथ्यात् नाथ्यास्तां नाथ्यासुः नाथ्याः नाथ्यास्तं नाथ्यास नाथ्यासं नाथ्यास्व नाथ्यास्म लुङि अनाथीत् अनाथिष्टाम् अनाथिषुः अनाथीः अनाथिष्टम् अनाथिष्ट अनाथिशम् अनाथिष्व अनाथिष्म लृङि अनाथिष्यत् अनाथिष्यताम् अनाथिष्यन् अनाथिष्यः अनाथिष्यतम् अनाथिष्यत अनाथिष्यम् अनाथिष्याव अनाथिष्याम एवञ्च उभयोः पदयोः अस्य थकारान्तस्य नाथ धातोः रूपाणि उक्तानि अग्रिमः धातुः नाध धकारान्तः वर्तते तवर्ग चतुर्थ धकारान्तः अयं धातुः नित्यम् आत्मनेपदी एव वर्तते अस्य परस्मैपदे प्रयोगो नास्ति अस्यापि धातोः नाथ धातुवत्
रूपाणि भवन्ति। नाधते नाधेते नाधन्ते नाधसे नाधेथे नाधध्वे नाधे नाधावहे नाधामहे इति लटि रूपाणि। लिटि ननाधे ननाधाते ननाधिरे ननाधिषे ननाधाथे ननाधिध्वे ननाधे ननाधिवहे ननाधिमहे। लुटि नाधिता नाधितारौ नाधितारः नाधितासे नाधितासाथे नाधिताध्वे नाधिताहे नाधितास्महे नाधितास्महे। लृटि नाधिष्यते नाधिष्येते नाधिष्यन्ते नाधिष्यसे नाधिष्येते नाधिष्यध्वे नाधिष्ये नाधिष्यामहे नाधिष्यामहे। लोटि नाधतां नाधेतां नाधन्तां नाधस्व नाधेतां नाधध्वं नाधै नाधावहै नाधामहै। लङि अनाधत अनाधेतां अनाधन्त अनाधथाः अनाधध्वं अनाधे अनाधावहि अनाधामहि। विधिलिङि नाधेत नाधेयातां नाधेरन् नाधेथाः नाधेयातां नाधेध्वं नाधेय नाधेवहि नाधेमहि। आशीर्लिङि नाधिशिष्ट नाधिशीयास्तां नाधिशीरन् नाधिशिष्ठाः नाधिशीयास्थां नाधिशीध्वं नाधिशीय नाधिशीवहि नाधिशीमहि। लुङि अनाधिष्ट अनाधिशातां अनाधिशत अनाधिष्ठाः अनाधिशाथां अनाधिध्वं अनाधिध्वं अनाधिषि अनाधिष्वहि अनाधिष्महि। लृङि अनाधिष्यत अनाधिष्येतां अनाधिष्यन्त अनाधिष्यथाः अनाधिष्येथां अनाधिष्यध्वं अनाधिष्ये अनाधिष्यावहि अनाधिष्यामहि। एवं अनयोः द्वयोरपि धातयोः रूपाणि संपूर्णानि जातानि। अग्रे धातुः वर्तते दध धारणे। धारणार्थकोऽयं धातुः दध। अयं रिदित् नास्ति, अदित् अस्ति। अत् इति यस्य स अदित्। अन्त्यः अकारः अनुदात्तः इत्संज्ञकः अनुदात्तेत् वर्तते, अतः आत्मनेपदी अस्ति। लटितु तथैव रूपाणि दधते दधेते दधन्ते दधसे दधेथे दधध्वे दधध्वे दधे दधावहे दधामहे। अत्र प्रक्रियायां किञ्चित् वैशिष्ट्यम् अतिरिक्तं कार्यं नासीत्, किन्तु अग्रे लिटि लकारे सन्ति अत्र विशिष्ट कार्याणि। तानि कानि सन्ति इति विवक्षायां सूत्रम् उद्ध्रियते। सूत्रमस्ति। प्रथमं सूत्रं पठितव्यं, तस्य व्याख्या विधेया, अनन्तरं रूपाणि वक्तव्यानि। सूत्रमस्ति अत एकहल् मध्ये नादेशादेर् लिटि। सूत्रेऽस्मिन् अतः इति षष्ठ्यन्तं षष्ठ्येकवचनान्तं पदमस्ति। एकहल् मध्ये इति समस्तं सप्तम् एकवचनान्तं पदमस्ति। अनादेशादेः समस्तं षष्ठ्येकवचनान्तं पदमस्ति। लिटि सप्तम् एकवचनान्तम् अस्ति। एतानि तु पदानि अत्र सूत्रे सन्ति। कियन्ति पदानि सन्ति? चत्वारि। अत्र अनुवृत्तयः अपि सन्ति। अङ्गस्य इत्यधिकारे सूत्रमस्ति
अंगस्य इत्यस्य अधिकारः अस्ति किंच एत अभ्यासलोपश्च इत्येतानि त्रीणि पदानि अनुवर्तनीयानि कस्मात् घ्वसोरेद्धावभ्यासलोपश्च इति सूत्रात् तत्र एत अपि वर्तते घ्वसोः एत अभ्यासलोपश्च तानि पदानि अत्र अनुवर्त्यन्ते एवं गम हन जन खन घसांग लोपः किंत्यननि अस्मिन् सूत्रे किंति इति पदं वर्तते सप्तम्यक वचनान्तम् तत्र ककारस्य नकारस्य च द्वन्द्वे कृते सति तस्य पुनः इत शब्देन बहुव्रीहिरस्ति अतः किंति इत्यस्य अर्थो भवति कितिङिति च तत्र ङिति इत्यस्य अनुवृत्तेः अत्र प्रयोजनं नास्ति यतोहि लिट् लकारः ङित् न भवति कित् भवति अतः किति इत्यस्यैव अनुवृत्तिः क्रियते एकदेशानुमत्या किङिति इति पदस्य एकदेशः यः कित् तस्य अनुवृत्तिरस्ति एतेषु अनुवृत्तेषु शत्सु सूत्रस्य अर्थः कः भविष्यति किंच अत्र लिटि इति यत् सप्तम्यन्तं पदम् अस्ति तत् आवर्तनीयम् तस्य पदस्य आवृत्तिः करणीया सकृत् उक्तम् अस्ति तस्य आवृत्त्या लिटि लिटि एवं उच्चारणं कर्तव्यम् अर्थ निर्धारण प्रसंगे तस्य प्रयोजनं ज्ञास्यते अस्माभिः एकं यत् लिटि इति पदं तत्र या सप्तमी सा निमित्त सप्तमी वर्तते तस्य च अन्वयः भवति अनादेशादेः इति पदे यः पदार्थैकदेशः आदेशः तेन सह लिटि इत्यस्य अन्वयः आदेशेन सह भवति लिटि इत्यत्र या सप्तमी सा निमित्त सप्तमी वर्तते अतएव लिटि अनादेशादेः अनयोः पदयोः अर्थः कृतः वृत्तिकारेण लिण् निमित्तादेशादिकं न भवति अयम् अर्थः कयोः पदयोः अस्ति लिटि अनादेशादेः अनयोः पदयोः अयम् अर्थः अस्ति कः अर्थः अस्ति लिण् निमित्तादेशादिकं न भवति अनादेशादेः इत्यत्र आदेश शब्दस्य आदि शब्देन सह बहुव्रीहिः अस्ति आदेशः आदिः यस्य स आदेशादिः बहुव्रीहि भवति पदार्थे अनेकमन्य पदार्थे भवति बहुव्रीहि अत्र अन्य पदार्थः कः अनुवृत्तं यदस्ति अंगस्य इति तदस्ति अन्य पदार्थः अतः अनादेशादेः इत्यस्य अन्वयः तेन अंगस्य इत्यनेन सह भवति आदेशः आदिः यस्य स आदेशादिः न आदेशादिः इति अनादेशादिः तस्य अनादेशादेः अंगस्य लिटि इति निमित्त सप्तम्यन्तस्य अन्वयः कुत्र अनादेशादेः इत्यस्य यः पदार्थैकदेशः आदेशः तेन तो लिटि अर्थात लिण् निमित्तकः यः आदेशः सः न भवति सः आदेशः आदिः न भवति यस्य अंगस्य तादृशं यत् अंगम् गम्यते अवगम्यते लिटि इति निमित्त सप्तम्यन्तस्य अन्वयः आदेश शब्देन सह कृत्वा अर्थः भवति लिन् निमित्तकः यः आदेशः सः आदिः न भवति यस्य अंगस्य तत् अंगम्
स एव अर्थः विवृतः लिन निमित्तादेशादिकं न भवति यदंगम। लिटम लकारम निमित्तीकृत्य आदेशादिकं न भवति यस्य अंगस्य तादृशं यत् अंगम तस्य। अंगस्य इत्यत्रापि षष्ठी वर्तते, सा षष्ठी अवयवावय विभाव संबंधे वर्तते। अतः अंगस्य इत्यस्य अर्थः अंगावयवः। कः अस्य अन्वयः अतः इत्यनेन। अंगावयवः यः अकारः तस्य अकारस्य। पुनः सः अकारः कीदृशः स्यात्? एक हल मध्ये स्थितः इति अध्याहार्यम्। एक हल मध्ये स्थितस्य। एक हल मध्ये इत्यस्य कः अर्थः? अत्र यः एक शब्दः अस्ति तस्य कः अर्थः? यतोहि एक शब्दोऽयं बहुवर्थः। एक शब्दस्य अनेके अर्थाः भवन्ति। एकाकारिका वर्तते। एकोऽन्यार्थे प्रधाने च प्रथमे केवले तथा साधारणे समानेल्पे संख्यायां च प्रयुज्यते। एकः शब्दः अन्ये अर्थे प्रयुज्यते। एक शब्दस्य अर्थः भवति अन्यः। प्रधाने अर्थे प्रयुज्यते एकः प्रधानः। प्रथमे अर्थे अपि प्रयुज्यते एक शब्दः एकः अर्थात् प्रथमः। केवले अर्थे अपि प्रयुज्यते केवलः असहायः। साधारणे समाने अल्पे येषु अपि अर्थेषु एक शब्दः प्रयुज्यते। किंच संख्यायाम् एक शब्दः एकत्व संख्यावाची अपि भवति। एक शब्दस्य बहवः अर्थाः सन्ति। तेषु अर्थेषु अत्र एक शब्दः किमर्थकः? कः अर्थः अत्र एक शब्दस्य? वृत्त्या ज्ञायते यत् अयम् अत्र एक शब्दः असहायवाची वर्तते। एक शब्दः अत्र असहायवाची वर्तते। एकः असहायः अर्थात् असंयुक्तः। फलितः अर्थः असंयुक्तः। एक हल मध्ये एकयोः अर्थात् असंयुक्तयोः हलोर मध्ये। एक हल मध्ये इत्यस्य अर्थः कहा जाता है असंयुक्तयोर हलोर मध्ये स्थितः यह अकारः। यह अकारः असंयुक्तयोर हलोर मध्ये स्थितः स्यात्। यस्मात् अकारात् पूर्वः अपि असंयुक्तः हल स्यात्, अकारात् परः अपि असंयुक्तः हल स्यात्। पूर्वत्र वा परत्र वा क्वचिदपि संयुक्तो न भवेत्। संयुक्ताक्षरो न भवेत्। एतादृशः यः अकारः अंगावयवः अकारः। तस्य अकारस्य किं भवति? अनेन सूत्रेण एत्वं भवति। एत् स्यात्। एत् इति अनुवृत्तं वसोरेद्धाभ्यासलोपश्च इति सूत्रात् तस्य अकारस्य एकारादेशो भवति। किंच द्वितीयम् अपि कार्यं भवति अभ्यासलोपः। अभ्यासलोपश्च धातोः यः अभ्यासः लिटि लकारे द्वित्वे कृते सति पूर्वस्य अभ्यास संज्ञा भवति। अभ्यासः यः अस्ति तस्य अभ्यासस्य लोपो भवति। प्रथमं तु हलादिशेष इत्यनेन हलादिशेषो भवति। तदनन्तरं यः अवशिष्यते तस्यापि लोपो भवति अनेन सूत्रेण। अर्थः सम्यक्तया ज्ञातः। यत्र लिटं निमित्तीकृत्य आदेशादिकं न भवति तादृशं यत् अंगम तादृशस्य अंगस्य अवयवः यः असंयुक्त हल मध्यस्थः अकारः ह्रस्वः अकारः प्रकरणम् अस्ति। तस्य अकारस्य स्थाने एकारः अभ्यासस्य लोपश्च। एतद्द्वयम् अपि भवति। कार्यद्वयं भवति। कुत्र भवति? पुनः लिटि आवृत्तेः फलम् आगतम्। एकस्य तु अन्वयः आदेशेन सह कृतः, अपरस्य अन्ते
लिटि लिटि परे सति यत्र लिट् परः भवति तत्र भवति इदं कार्यद्वयम्। अत्र इदानीं सूत्रस्य अर्थः यदा अवगतः तदा अनेन सूत्रेण तु किति किति लिटि परे भवति। कीदृशे लिटि? किति लिटि। किति इत्यपि अनुवृत्तम् अस्ति गमहन् जनखं घशाम इति सूत्रात्। तो कित् यह लिट् तस्मिन् परे भवति, अकिति लिटि न भवति। आत्मनेपदे तु सर्वेपि लिडादेशाः कितः एव सन्ति असंयोगात् लिट् कित् इति सूत्रेण। असंयोगात् परः अपित् लिट् कित् स्यात्। आत्मनेपदे सर्वेपि अपितः सन्ति। तो आतां झौताश अथम ध्वम इड बहि महिं कोऽपि पित् नास्ति। तो सर्वे कितः एव सन्ति। परस्मै पदे सर्वे कितो न भवन्ति। तिप् सिप् मिप् एते पितः सन्ति। अतः तेषां ये आदेशाः तिपः आदेशः णल्, शिपः आदेशः थल्, मिपः आदेशः णल् ते कितो न भवन्ति। अतः तेषु परेषु एत्वाभ्यास लोपौ प्राप्तौ न भवतः। अतः तत्रापि शेटि थलि अयम् अकित् वर्तते थल् तस्मिन् शेटि थलि परे एत्वाभ्यास लोपार्थं द्वितीयमपि सूत्रम् अस्ति थलि च शेटि। अन्यः सर्वः अर्थः स एव। शेटि थलि परे अपि एत्वाभ्यास लोपौ भवतः। यावान् अर्थः अस्ति अतः एकल मध्ये इति सूत्रस्य तावान् सर्वोऽपि अर्थः अस्य सूत्रस्य अस्ति। केवलं तत्र किति लिटि इति अस्ति तत् स्थाने अत्र थलि च सेटि इति वर्तते। सेटि थलि परे अपि हेत्वाभ्यास लोपो भवतः। एवं प्रकारेण अनयोः सूत्रयोः अर्थौ विवृतौ। इदानीं यदि समयाभावो अनुभूयते तर्हि एतस्य सूत्रार्थस्य प्रयोगे संगतिः अग्रिमे पाठे अस्माभिः करिष्यते। तदनन्तरं रूपाणि वक्ष्यन्ते। अत्रैव पाठविरामो भवतु। ओम शान्तिः शान्तिः शान्तिः।